वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। व्याकरणस्य पूर्वतनेषु केषुचित् पाठेषु अस्माभिः व्याकरणवर्णमालाविषये आलोचना आरब्धा अस्ति। तत्र ह्रस्वः दीर्घः स्वरितः इति संज्ञा कथं भवति, उदात्तः अनुदात्तः स्वरितश्च इति संज्ञात्रयं कथं भवति, ततः परम् अनुनासिकः अननुनासिकश्च कः इति एवं रूपेण सूत्राणि गतानि। ऊकालो झ्रस्वदीर्घप्लुतः उच्चैरुदात्तः नीचैरनुदात्तः समाहारः स्वरितः मुखनासिका वचनोऽनुनासिकः इति एवं रूपेण तत्र सूत्राणि गतानि, एवञ्च तत्तद्विषयाः आलोचिताः। वर्णोच्चारणकाले नाभिदेशात् प्रयत्नेन वायुः ऊर्ध्वं गच्छति। नाभिदेशात् कश्चित् प्रयत्नः क्रियते। यदा वयं वर्णम् उच्चारयामः तदा नाभिदेशात् वायुः ऊर्ध्वगमनम् आरभते। यद्यपि वायुः केवलं यत् अस्माकं वायोः विषये नियामकम् अस्ति, फुस्फुसम् इत्यादिकं यत्किमपि उच्यताम्, लङ्ग्स्, ततः एव, परन्तु तदर्थं प्रयत्नस्तु नाभिदेशात् भवति इति अत्र भेदः। तर्हि नाभिदेशात् प्रयत्नेन प्रेरितः वायुः प्राणः इति उच्यते। अयं प्राणः ऊर्ध्वं गच्छति। तदा सः जिह्वायाः अग्रम् उपाग्रं मध्यं मूलं च मुखे विभिन्नेषु स्थानेषु वायुं विधारयति। वायुं विधारयति इत्यस्य अर्थः, यथा जिह्वायाः अग्रभागः दन्तमूले तथा स्थितिं करोति येन यया वायोः मार्गावरोधः भवति। वायुं विधारयति इत्यस्य अर्थः मार्गावरोधं करोति। एवं अयं वायुः यदा इत्थं विधार्यते तदा अयं विधार्यमाणः वायुः मुखे तत्तत् स्थानम् अभिहन्ति, तत्र तत्र अभिघातं करोति, आघातं करोति इत्यर्थः। एवञ्च एवं रूपेण वायुना स्थानाभिघातः कृतः चेत् वर्णः उत्पद्यते इति वयम् अनुभवामः। अहमपि अधुना वदामि। तर्हि नाभिदेशात् प्रयत्नेन प्रेरितः प्राणः नाम वायुः ऊर्ध्वं यदा आगच्छति तदा मध्ये मध्ये पंचसु स्थानेषु, व्याकरणदृष्ट्या पंचसु स्थानेषु अयं वायुः विधार्यते। विधार्यमाणः अयं वायुः मार्गावरोधः यदा वायोः भवति तदा तत् स्थाने आघातं करोति। आघातं करोति चेत् ध्वनिः उत्पद्यते, वर्णः उत्पद्यते। अयं वर्णाभिव्यञ्जक ध्वनिः एवं विधार्यमाणेन वायुना अभिघात द्वारा यः ध्वनिः उत्पाद्यते सः वर्णाभिव्यञ्जक ध्वनिः इति। एवं मुखस्य यस्मिन् स्थाने वायुः एवं अभिघातं करोति अथवा वायोः अभिघातः भवति तस्मिन् स्थाने वर्णध्वनिः उत्पद्यते इति आयातम्। तत् स्थानम् एव तस्य उच्चारणस्थानं कथ्यते। यथा क इति वक्तव्यं चेत् जिह्वायाः मूलभागः अत्र वायुनलिकां क्वचित् वायुनलिकया सह तथा स्थितौ आयाति येन नाभिदेशात् प्रयत्नेन प्रेरितः वायुः विधारितः भवति। एवञ्च अयं विधार्यमाणः वायुः तत्र अभिघातं करोति। तत्र अभिघातः कृतः चेत् क इति ध्वनिः श्रूयते। तर्हि इदं स्थानं यत्र एवं रूपेण कण्ठावरोधः कृतः अथवा नलिकावरोधः कृतः
तत्स्थानमेव तस्य उच्चारणस्थानं कथ्यते। एवं रूपेण जिह्वायाः मूले जिह्वायाः मूलभागः यः वर्तते तत्र कंठे वायुं विधारयति स वायुः कंठम् अभिहन्ति। ततः स्थानाभिघातात् अ क ह इति वर्णध्वनयः उत्पद्यन्ते। अतः अकारस्य ककारस्य हकारस्य वा उच्चारणस्थानं कण्ठः इति कथ्यते। एवं रूपेण अन्येषां विषये अपि अस्माभिः इतः पूर्वमपि आलोचितम् अस्ति। तानि तानि स्थानानि अस्माभिः आलोचितानि। अधुना अस्माभिः यत् आलोचनीयमस्ति तत् किमिति चेत् कस्य वर्णस्य किं स्थानम् इति विषये व्याकरणे अ, किम् उक्तमस्ति, ताः पङ्क्तयः कः अथवा तद्विषये सूत्रं किम्। अस्माभिः इतः पूर्वं अ, ओ ह्रस्वदीर्घप्लुताः के, परन्तु तेन सूत्रेण उच्चारणस्थानं नोक्तम्। उदात्तः अनुदात्तः स्वरितः इति केवलं स्वराणां विषये वर्तते, व्यञ्जनानां विषये नास्ति। उच्चारणस्थानमपि तत्र तथा स्पष्टं न कृतम्। केवलं तत्तत्स्थानस्य ऊर्ध्वभागे निष्पन्नः अच् अधोभागे निष्पन्नः अच् इति एवं रूपेण किञ्चित् विभागस्तु जातः। परन्तु सर्वेषां स्थानानां किं कस्य स्थानम् इति विषये अथवा स्थाननिर्देशे विषये किमपि सूत्रं तावत् न गतं। तर्हि तथा सूत्रं किं व्याकरणे वर्णानां विषये एवं रूपेण किं सूत्रम् इति तत्र प्रश्नः उदेति। तर्हि अत्र तदर्थं व्याकरणशास्त्रे सूत्रं किम् इति चेत् तत् सूत्रमस्ति तुल्यास्य प्रयत्नं सवर्णम्। तत् तदित्थं वर्तते तुल्यास्य प्रयत्नं सवर्णं किञ्चित् तत्र पटलं पश्यामः। तुल्यास्य प्रयत्नं सवर्णम् एवं तुल्यास्य प्रयत्नं सवर्णम्। अस्य विषये किञ्चित् आलोचना कर्तव्या वर्तते। तर्हि किमिदं तुल्यास्य प्रयत्नं सवर्णमिति चेत् तत्र सम्प्रति तत्र गूगल मध्ये किं दृश्यते भो भवतः। तदेकवारं मां ज्ञापयतु। गूगल मध्ये भवता किं दृश्यते। That file, Google Docs. नैव, सू- तत्र किं पठति भवान्। सूत्रार्थः यस्य वर्णस्य येन वर्णेन नैव, तुल्यम् उच्चारणस्थानम्। अद् एवं वा। प्रतीक्षस्व किञ्चित् पुनः। अधुना किम् आयाति। तुल्यास् तुल्यास्य प्रयत्नं सवर्णम्। अर्थात् यस्मिन् यस्मिन् फलके पाठः क्रियते तत् स एव फलकः अत्र अस्ति किल। न न न, उपरि उपरि अन्य टैब अपि तदपि दृश्यन्ते। दृश्यते। एवं स्थितिः वर्तते। भवतु तर्हि तत्र काचित् व्यवस्था कर्तव्या स्यात्। अपरं टैब् अपि दृश्यते चेत् तेन किञ्चित् भ्रमः उत्पद्यते। क्षणं तिष्ठ तावत्। क्षणं तिष्ठ तावत्।
किंचित व्यवस्था कर्तव्या वर्तते। का व्यवस्था इति चेत् तत्र तुल्यास्य प्रयत्नं सवर्णम् इति यत् सूत्रं वर्तते तत्र इदं संज्ञासूत्रमस्ति। एवञ्च अस्मिन् सूत्रे सूत्रस्य अर्थः कर्तव्यः किल सर्वादौ। तर्हि तुल्य हास्य प्रयत्नं सवर्णम् एवं रूपेण अयं पदच्छेदः वर्तते। अत्र पदद्वयमस्ति। स्क्रीन् तुल्य शेर् स्क्रीन् हम्म? शेर् न भवति। स्क्रीन् स्क्रीन् शेर् शेर् न भवति। करोमि। अधुना आगतं किल। आम्। हम्म। तर्हि तत्र तुल्यास्य प्रयत्नम् इति सूत्रं तत्र तुल्य आस्य प्रयत्नं सवर्णम् इति एवं रूपेण पदच्छेदः वस्तुतः तुल्यास्य प्रयत्नम् इति एकं पदं सवर्णम् इति अपरं पदं तुल्यास्य प्रयत्नम् इति समासः। तुल्यास्य प्रयत्नम् इति समासः वर्तते। तत्र इदं यदुक्तं संज्ञासूत्रं तत्र पदद्वयं तुल्यास्य प्रयत्नम् इति प्रथमान्तं वर्तते। इयं प्रथमा विभक्तिः सवर्णम् इति अपि प्रथमान्तं पदं वर्तते। सवर्णम् इति संज्ञा वर्तते। तुल्यशब्दस्य अर्थः सदृशः इति। आस्य शब्दस्य अर्थः मुखम् इति। तत्र एवञ्च अ, यद्यपि आस्य इति शब्दस्य मुखमिति अर्थः वर्तते तथापि अस्मिन् सूत्रे मुखे भवम् आस्ये आस्ये मुखे भवम् आस्यम् इति एवं रूपेण बोद्धव्यम्। अर्थात मुखे किं भवति भोः मुखे स्थानं भवति विविधानि स्थानानि भवन्ति। वस्तुतः मुखे जिह्वा भवति मुखे दन्ताः भवन्ति। एवं रूपेण मुखे तालुभागः वर्तते उपरितनभागः अधस्तनभागः कण्ठभागः उपजिह्वा इति सर्वं मुखे स्थीवनमपि भवति मुखे ध्वनिरपि भवति मुखे भवमिति बहुविधं भवति। अत्र किम् अपेक्षितम् इत्यस्य तर्हि मुखे मुखे भवम् आस्ये भवम् आस्यम् तर्हि मुखे विद्यमानम् इत्यर्थः। एवञ्च अस्मिन् प्रकरणे मुखे तालु दन्ताः मूर्धा ओष्ठौ कण्ठाः इति पञ्चस्थानानि अपेक्षितानि। प्रकरण उपयोगितया आस्य शब्दस्य अयम् अर्थः अत्र अङ्गीक्रियते। एवञ्च प्रकृष्टः यत्नः प्रयत्नः इति एवं रूपेण प्रादितत्पुरुषसमासः वर्तते। प्रकृष्टः यत्नः प्रयत्नः आस्यञ्च प्रयत्नः च आस्य प्रयत्नौ आस्यञ्च प्रयत्नः च आस्य प्रयत्नौ इतरेतरयोगद्वन्द्वः तुल्यौ आस्य प्रयत्नौ यस्य तुल्यौ आस्य प्रयत्नौ यस्य तुल्यौ आस्य प्रयत्नौ इति यथा आस्य इति शब्दस्य कः अर्थः चेत् वस्तुतः मुखम् इति अर्थः। परन्तु अत्र किं कर्तव्यम् आस्ये भवम् आस्य अर्थात् मुखे भवम् आस्यम् इति तत्र अपरः कश्चित् प्रत्ययः योज्यते तेन। तर्हि मुखे विद्यमानं किं तदिति चेत् तालु आदि स्थानं तालु आदि स्थानानि
अत्र स्थानानि एव अस्माकं प्रकरणोपयोगितया ग्राह्यानि। तत्र जालसम्पर्कः मन्दः इति उक्तं। ध्वनिः स्पष्टः अस्ति वा? आम् स्पष्ट अस्ति। स्पष्टः अस्ति। अन्यथा भिन्नम् एकम्। अत्र तेन तथा सङ्केतः प्रदर्शितः यदत्र अधुना अधुनापि स्पष्टोऽस्ति ध्वनिः। आम् ओम सम्यक्। भवतु। तर्हि मुख्य विद्यमानं ताल्वादिस्थानं तर्हि एवञ्च प्रकृष्टः किं जातं भोः सम्पर्कः सम्पर्कच्छेदः इत्येवं दृश्यते। प्रकृष्टः यत्नः यत्नः प्रयत्नः एवं आस्यञ्च प्रयत्नः च आस्य प्रयत्नौ इत्येवं रूपेण द्वन्द्वसमासः भवति। इतरेतरयोगद्वन्द्वः। तुल्यौ आस्य प्रयत्नौ ययोः अथवा येषां तुल्यौ आस्य प्रयत्नौ यस्य इति कृतं चेत् तत्र वर्णजालस्य इति कर्तव्यम्। अर्थात् येषां येषां मुखे स्थानं प्रयत्नः च इति द्वौ तुल्यौ। तुल्यौ इत्यस्य अर्थः सदृशौ। तुल्यौ आस्य प्रयत्नौ यस्य वर्णसमुदायस्य अथवा वर्णजालस्य इति शब्दः व्यवह्रियते। यस्य वर्णजालस्य तद्वर्णजालं कीदृशमिति चेत् तुल्यास्य प्रयत्नम् इति एवं रूपेण शब्दः निष्पन्नः। तुल्यशब्दस्य अर्थः सदृश इति। तत्तुल्यः तत्सदृशः तेन तुल्यः इति एवं रूपेण तस्य अर्थः सदृशः इति ग्राह्यः। एवञ्च तत्र अधुना यः अर्थः भवति यत् यस्य वर्णजालस्य कः अर्थः अत्र अस्माभिः लिखितः वर्तते। यस्य अधुना एतावता यदागतं यस्य वर्णजालस्य अथवा यस्य वर्णस्य अत्र सूत्रार्थः यः लिखितः अस्ति सः एवं यस्य वर्णस्य येन वर्णेन तुल्यम् अर्थात् सदृशम् उच्चारण स्थानं किंच तुल्यः आभ्यंतर प्रयत्नः एतद्विषये विस्तारः भविष्यति। अत्र तु केवलं प्रयत्नः इति उक्तम्। अत्र आभ्यंतर प्रयत्नः तर्हि कति प्रयत्नाः तद्विषये अग्रे विस्तारः भविष्यति। तर्हि यस्य वर्णस्य येन वर्णेन तुल्यम् उच्चारणस्थानं किंच तुल्यः आभ्यंतर प्रयत्नः भवति तौ मिथः सवर्णौ। अर्थात एकः वर्णः अपरवर्णस्य सवर्णः सवर्ण इति संज्ञा भवति। यथा एकः बालकः वर्तते। स एकाकी एकः एव पुत्रः। ततः परं तस्य एकः सहोदरः जातः। तर्हि अधुना अयं यः ज्येष्ठः वर्तते सः कनिष्ठस्य भ्राता एवं कनिष्ठः अपि ज्येष्ठस्य भ्राता। तर्हि अत्र द्वयोः मध्ये का संज्ञा व्यवह्रियते भ्राता इति। यथा अस्य अयं यः बालकः वर्तते तस्य काचित् माता भवति कश्चित् पिता भवति। तर्हि तदा अयं पुत्रः इति संज्ञया व्यवह्रियते।
तत्र अस्य संज्ञा पुत्रः जन्मदात्री वर्तते तस्याः संज्ञा माता, जन्मदाता वर्तते तस्य संज्ञा पिता इति। तर्हि पिता पुत्रः इति परस्परसम्बन्धः वर्तते। परन्तु यदा अस्य सहोदरः अनुजः आगतः तदा अस्य संज्ञा अपि भ्राता एवञ्च अनुजस्यापि संज्ञा भ्राता, परस्परं भ्राता इति संज्ञा। तौ मिथः भ्रातरौ, तौ एवं रूपेण वयं वक्तुं शक्नुमः। तौ मिथः इति अव्ययमस्ति परस्परं, परस्परं मिथः परस्परं, तौ मिथः भ्रातरौ। अत्र यथा शब्दप्रयोगः भवति तद्वदत्र तौ वर्णौ सवर्णौ, मिथः सवर्णौ, अर्थात अयं तस्य सवर्णः सः अस्य सवर्णः। प्रथमवर्णः द्वितीयवर्णस्य सवर्णः भवति, द्वितीयवर्णः प्रथमवर्णस्य सवर्णः भवति। सवर्णसंज्ञा इति एवम् अत्र संज्ञा इति नाम वर्तते। तस्मात् एवं रूपेण तर्हि किम् आवश्यकमस्ति? सवर्णसंज्ञाविधानार्थं किम् आवश्यकम्? तेन वर्णेन तुल्यम् उच्चारणस्थानम् अपेक्षितं, तेन वर्णेन तुल्यः आभ्यन्तरप्रयत्नः अपेक्षितः अस्ति। तर्हि अस्माकम् अत्र स्पष्टम् अवगन्तव्यं स्यात् कस्य उच्चारणस्थानं किमस्ति, एवञ्च कस्य वर्णस्य प्रयत्नः कः। तदनन्तरमेव वयं निर्णेतुं शक्नुमः तुल्यता अस्ति न वा, सादृश्यम् अस्ति न वा इति विषये। तर्हि अत्र उच्चारणविषये व्याकरणे इत्थं किञ्चित् आयाति। किमिदमिति चेत् उच्चारणस्थानानि कानि तदत्र लिखितमस्ति। अकुह विसर्जनीयानां कण्ठः, इचुयशानां तालु, ऋटुरसाणां मूर्धा, लृतुलसानां दन्ताः, उपुपध्मानीयानाम् ओष्ठौ, न्यमगणनानां नासिका च, एदैतोः कण्ठतालु, ओदौतोः कण्ठोष्ठम्, वकारस्य दन्तोष्ठम्, जिह्वामूलीयस्य जिह्वामूलम्, नासिकानुस्वारस्य इति एवं लिखितमस्ति व्याकरणशास्त्रे। तत्र अस्माभिः अग्रिमपङ्क्तौ स्थापितम्। किम् इदम् अकुह विसर्जनीयानां कण्ठः? तर्हि अ इत्यनेन अवर्णः, ततः परं कु इत्यनेन किं बोद्धव्यं? कवर्गः। कवर्गः इत्युक्ते किम् इति चेत् क, ख, ग, घ, ङ एते वर्णाः। ततः परं विसर्जनीयः। अत्र अयं प्रश्नः उदेति, कोऽयं विसर्जनीयः? इतः पूर्वं नैव आलोचितः। अग्रे एतद्विषये अस्ति, विसर्गः कः भवति इति विषये उक्तमेव अस्ति अग्रे। तदानीं तत् स्पष्टं यत्तस्य यदा स्थानम् आगमिष्यति तदा वयम् आलोचनां कुर्मः। अकु मध्ये अस्ति ह, अकु ह, ह इति हकारः। तर्हि अत्र किं किम् आयातम्? अवर्णः, कुवर्गः, कु इति कवर्गः, कु इत्यस्य अर्थः कवर्गः, स च क ख ग घ ङ, ततः परं हकारः विसर्जनीयः। तर्हि समासः क्रियते चेत् अह च, कुः च, हश्च, विसर्जनीयश्च, अकुह विसर्जनीयाः इति शब्दः निष्पन्नः भवेत्। अकुह विसर्जनीयाः इति तस्य यदि षष्ठी क्रियते तर्हि अकुह विसर्जनीयानां, तत्रापि इदम् अत्र अकुह विसर्जनीयानां कण्ठः इति उक्तमस्ति। परन्तु कण्ठः इति किम्? अकुह विसर्जनीयानाम् उच्चारणस्थानं कण्ठः इति अत्र सम्पूर्णं वाक्यं बोद्धव्यम्। तर्हि तत्र मध्ये मध्ये उच्चारणस्थानम् इति शब्दः स्थापनीयः। तद्वद् यदि अत्र गच्छामः तर्हि इचुयशानाम् उच्चारणस्थानं तालु इति कर्तव्यं स्यात्। तर्हि किम् इदम् इचुयशानाम् इति? तर्हि इचुयशानाम् इत्यस्य अर्थः अधुना यथा अत्र किं कृतम्? अ इति अवर्णः, कु इति कवर्गः, हकारः विसर्जनीयः इति एवं कृतं। तद्वदत्र
इ इत्यस्य अर्थः इ इति एकः वर्णः। ततः परं चु इत्यस्य अर्थः च वर्गः। तत्र किं किम् अस्ति च वर्गे इति चेत् च, छ, ज, झ, ञ इति एते वर्णाः सन्ति। इचु य यकारः, य इति वर्णः। ततः परं श इति वर्णः। तर्हि ईचु य श एतेषां यदि समुदायः क्रियते, द्वन्द्वः क्रियते, तर्हि द्वन्द्वसमासे किं स्यात्? इचु यशाः। एवञ्च इचु यश तेषाम् इति षष्ठी क्रियते चेत् इचु यशानाम्। एवञ्च किम् अत्र आनेतव्यमस्ति? इचु यशानाम् उच्चारणस्थानं किमिति चेत् तालु। इचु यशानाम् उच्चारणस्थानं तालु इति अर्थः आयाति। तर्हि अत्र व्याकरणशास्त्रे एवं रूपेण प्रदर्शनं कृतमस्ति। अत्र स्पष्टं स्यात् ऋ टु रसाणां मूर्धा। तर्हि ऋ वर्णः, टु इति ट वर्गः, रेफः, शकारश्च एतेषां ऋटुरसाणां मूर्धा इति स्थानम् अस्ति। एवञ्च अस्माभिः स्थानविषये आलोचना कृता वर्तते। व्याकरणे कथं लिखितमस्ति इति वयं सम्प्रति पश्यामः। तर्हि एवञ्च अत्र लिखितमस्ति लु तु लसानां दन्ता। तर्हि लु तु लस, लु वर्णः वर्तते, लु तु इत्यस्य अर्थः त वर्गः, ल वर्णः, सकारः इति एते तेषां लुतुलसाः तेषाम् उच्चारणस्थानं दन्ताः। दन्ताः इत्यस्य अर्थः दन्तमूलम् इति अस्माभिः आलोचितमेव अस्ति। उपूपध्मानीयानाम् ओष्ठौ। अत्र उपूपध्मानीयानाम् एवमस्ति। किम् इदम् उपूपध्मानीया? उ इति एकः वर्णः, उ इति पवर्गः। ततः परम् उपध्मानीयः इति अस्ति, उपध्मानीयः। अयम् उपध्मानीयोऽपि कः इति विषये अग्रे वचनमस्ति व्याकरणे, अस्मिन्नेव सूत्रे अथवा अग्रिमसूत्रे क्वचित् एतद्विषये वचनमस्ति। तस्मात् तदा वयं पश्यामः। तर्हि उकारः पवर्गः उपध्मानीयः इति एतेषाम् उच्चारणस्थानम् ओष्ठौ, ओष्ठौ उच्चारणस्थानमस्ति। द्वौ ओष्ठौ इति अत्र बोद्धव्यम्। एकः ओष्ठः न, ओष्ठौ इति उच्चारणस्थानम्। अत्र लिखितमस्ति ञमगणनानां नासिका च, ञमगणनानां नासिका च। अर्थात् यमगणन ञ एतेषामेव ग्रहणं करोमि। ञ म ङ न एवञ्च न एतेषाम् उच्चारणस्थानं लिखितमस्ति नासिका च। नासिका च इत्यस्य अर्थः नासिका अपि। तर्हि किम् अन्यदस्ति इति? तर्हि इतः पूर्वं किमपि उक्तं वा? आम् उक्तं। किम् उक्तं? यथा अत्र पश्यामः, अपूह विसर्जनीयानां कण्ठः इति उक्तमस्ति। तर्हि कु मध्ये किम् आयाति अस्माभिः आलोचितं। कु मध्ये किम् अस्ति? क, ख, ग, घ, ङ। तर्हि अत्र ङकारस्य उच्चारणस्थानं कण्ठः अस्ति। एवं ञकारस्य उच्चारणस्थानं तालु वर्तते। अत्र ऋकारस्य न, टु मध्ये ट ठ ड ढ ण इति वर्तते। तर्हि तत्र ट ठ ड ढ न, अत्र नकारः वर्तते। नकारस्य उच्चारणस्थानं मूर्धा अस्ति। लुतु लसानां, लुतु मध्ये किं किम् अस्ति चेत् त थ द ध न। तर्हि नकारस्य उच्चारणस्थानं दन्तः इति वर्तते। उपु पु मध्ये प वर्गः वर्तते, प फ ब भ म। मकारस्य उच्चारणस्थानम् ओष्ठौ। तर्हि य म ङ न न एतेषाम् उच्चारणस्थानानि इतः पूर्वम् उक्तानि सन्ति। यकारस्य तालु, मकारस्य ओष्ठौ, ङकारस्य कण्ठः, णकारस्य मूर्धा, नकारस्य च तालु इति एवं रूपेण पूर्वं स्थानानि उक्तानि सन्ति। अधुना उक्तं नासिका च, अर्थात् यथा ङकारं गृह्णीमः कवर्गस्य, तर्हि तस्य उच्चारणस्थानं, ङकारस्य उच्चारणस्थानं पूर्वमुक्तं कण्ठः। अधुना उक्तं नासिका च, तर्हि अस्य उच्चारणस्थानं कण्ठः नासिका च इति आगतम्। एवं रूपेण ञकारस्य उच्चारणस्थानं तालु नासिका च,
मकारस्य ओष्ठौ नासिका च, णकारस्य मूर्धा नासिका च, नकारस्य दन्ताः नासिका च इति एवं रूपेण अत्र विस्तरः भवति। ततः परम् एदैतोः कण्ठतालु इत्युक्तमस्ति। किमिदम् एदैतोः? यदि अत्र पाणिनिमुनिः पाणिनिमुनिः न वैयाकरणः मुनिना अपि एवं कृतमस्ति। ऊर्ध्विरादैच् इत्यादि स्थलेषु किमपि कश्चित् अथवा एवं व्यवस्था क्रियते। का इयं व्यवस्था इति चेत् पाणिनिमुनिः ज्ञापयितुम् इच्छति अथवा वैयाकरणाः आचार्याः ज्ञापयितुम् इच्छन्ति। ए ऐ इति अनयोः अनयोः इति वक्तव्यमस्ति। तर्हि ए ऐ अनयोः ए ऐ इति एतयोः समीपं स्थापनं क्रियते चेत् किं भवति? पूर्वः यः एकारः भवति तस्य अय इति परिणामः भवति, ततः परम् ऐ वर्तते। तर्हि अयं समुदायः अयै इति भविष्यति। परन्तु अयै इति यदि समुदायः भविष्यति तदा अत्र कः वर्णः अपेक्षितः वर्तते इति ज्ञानं न स्यात्, काठिन्यं स्यात्, स्पष्टावबोधः न स्यात्। सूत्रविषये उक्तं किल, अल्पाक्षरमसन्दिग्धं, तत्र सन्देहः स्यात्। सूत्रम् असन्दिग्धम् अपेक्षितं, व्याकरणवचनम् असन्दिग्धम् अपेक्षितं। तस्मात् अत्र किं क्रियते? एकारात् परम् एकः तकारः योज्यते, पुनः ऐकारात् परम् एकः तकारः योज्यते। तदा एत् एत् च ऐत् च, तर्हि अनयोः मेलनं यदा समासः भवति तदा मेलनं भवेत्। तर्हि एदैत् इति एवं रूपेण शब्दः निष्पन्नः भवेत्, प्रातिपदिकम् एदैत्। परन्तु अत्र एकारः वर्तते, ऐकारः वर्तते, द्वौ स्तः, तस्मात् एतस्य द्विवचनम् आवश्यकं। तर्हि एदैतौ इति, एदैतौ तयोः षष्ठी द्विवचनं कर्तव्यमस्ति, तयोः उच्चारणस्थानं। तर्हि मरुत् शब्दस्य षष्ठी द्विवचनं किं? मरुत् इति शब्दः वर्तते, तस्य षष्ठी द्विवचनं मरुत्, मरुतोः इति भवति इति वयं जानीमः। मरुतोः। तद्वदत्र एदैत् इति मूलशब्दः वर्तते, एदैत्, तस्य षष्ठी द्विवचनं किं स्यात्? तस्य षष्ठी द्विवचनं स्यात् एदै एदैतोः इति एवं षष्ठी द्विवचनं स्यात्। तर्हि एदैतोः उच्चारणस्थानम् अर्थात् एकारस्य ऐकारस्य च उच्चारणस्थानं किम् इति चेत् कण्ठः तालु च अनयोः समाहारः, कण्ठतालु, कण्ठः तालु च अनयोः समाहारः। तर्हि समाहारः कृतश्चेत् कण्ठतालु इति शब्दः भवति। कण्ठतालु, तालु इति शब्दः नपुंसकलिङ्गी वर्तते। कण्ठः च तालु च, कण्ठतालु इति उच्चारणस्थानम्। एवं रूपेण अत्र एकारैकारयोः उच्चारणस्थानं कण्ठतालु, कण्ठः तालु च। ओकार औकार इति अनयोः इति बोद्धव्यमस्ति। तर्हि किं कर्तव्यं? तर्हि ओत् औत् इति कृतं, तयोः समासः कृतः चेत् ओदौत् इति भवति, तयोः ओदौतोः इति भवति। ओदौतोः कण्ठोष्ठं, कण्ठः च ओष्ठं च, कण्ठः च ओष्ठौ च एवं भवति। कण्ठः च ओष्ठौ, ओष्ठं नहीं, ओष्ठौ च, तदा समाहारः कृतः चेत् अनयोः समाहारः, तर्हि कण्ठोष्ठम् इति शब्दः निष्पद्यते। तर्हि ओकार औकारयोः कण्ठोष्ठम् इति उच्चारणस्थानं। वकारः वर्तते, तस्य च दन्तोष्ठम्, तद्विषये अस्माभिः आलोचना कृता वर्तते। उपरितना दन्तपङ्क्तिः, अधस्तनः, अधस्तनः, ओष्ठः, द्वयोः मेलनं क्रियते चेत् व इति उच्चारणं भवति इति पूर्वम् अस्माभिः आलोचितं। तर्हि दकारस्य उच्चारणस्थानं, वकारस्य उच्चारणस्थानं दन्तोष्ठम्। जिह्वामूलीयः कश्चित् वर्णः भवति, तद्विषये अग्रे वचनमस्ति, किं जिह्वामूलीयः, किं कः उपध्मानीयः इति विषये। तर्हि परन्तु तस्य उच्चारणस्थानं किम्, अत्र निर्देशः कृतः।
जिह्वामूलीयस्य उच्चारणस्थानं जिह्वामूलम् एवञ्च नासिकानुस्वारस्य अनुस्वारस्य उच्चारणस्थानं नासिका केवलं नासिका अन्यत् स्थानं मुखस्थं नास्ति एतद्विषयेपि आलोचना पूर्वं जाता वर्तते तस्मात् नासिका इति अस्य उच्चारणस्थानम् अनुस्वारस्य तस्य उच्चारणं कथं कर्तव्यम् इत्यपि किञ्चित् आलोचितमस्ति इतोपि किञ्चित् अग्रे आलोचनं करिष्यते एतावता अद्यतनः पाठः अस्माभिः अत्र समाप्यते अग्रिमः पाठः अग्रे भविष्यति ओम